41st shloka. Words: Papotpata पापोत्पात Vimochanaya. विमोचनाय। Will join. Papotpata Vimochanaya पापोत्पात विमोचनाय। Ruchiraishwaryaya रुचिरैश्वर्याय। Mrityunjaya. Mrityunjaya. Full line. पापोत्पात विमोचनाय रुचिरैश्वर्याय मृत्युञ्जय। पापोत्पात विमोचनाय रुचिरैश्वर्याय मृत्युञ्जय। स्तोत्रध्यान स्तोत्रध्यान नतिप्रदक्षिण नतिप्रदक्षिण सपर्यालोकनाकर्णने। सपर्यालोकनाकर्णने। Full line. स्तोत्रध्यान नतिप्रदक्षिण सपर्यालोकनाकर्णने। स्तोत्रध्यान नतिप्रदक्षिण सपर्यालोकनाकर्णने। जिह्वा जिह्वा चित्तशिरोङ्घ्रि चित्तशिरोङ्घ्रि हस्तनयन हस्तनयन श्रोत्रैरहं श्रोत्रैरहं। Will join. जिह्वा चित्तशिरोङ्घ्रि हस्तनयन श्रोत्रैरहं। जिह्वा चित्तशिरोङ्घ्रि हस्तनयन श्रोत्रैरहं। प्रार्थितो प्रार्थितो। Full line. जिह्वा चित्तशिरोङ्घ्रि हस्तनयन श्रोत्रैरहं प्रार्थितो। जिह्वा चित्तशिरोङ्घ्रि हस्तनयन श्रोत्रैरहं प्रार्थितो। माम् माम् आज्ञापय आज्ञापय तन्निरूपय तन्निरूपय मुहुः मुहुः मामेव मामेव मा मा मे वचः। मे वचः। Full line. माम् आज्ञापय तन्निरूपय मुहुः कम मामेव मामे वचः। माम् आज्ञापय तन्निरूपय मुहुः मामेव मामे वचः। With tune. पापोत्पात विमोचनाय रुचिरैश्वर्याय मृत्युञ्जय। पापोत्पात विमोचनाय रुचिरैश्वर्याय मृत्युञ्जय। स्तोत्रध्यान नतिप्रदक्षिण सपर्यालोकनाकर्णने। स्तोत्रध्यान नतिप्रदक्षिण सपर्यालोकनाकर्णने। जिह्वा चित्तशिरोङ्घ्रि हस्तनयन श्रोत्रैरहं प्रार्थितो। जिह्वा चित्तशिरोङ्घ्रि हस्तनयन श्रोत्रैरहं प्रार्थितो। माम् आज्ञापय तन्निरूपय मुहुः। माम् आज्ञापय तन्निरूपय मुहुः। मामेव मामे वचः। मामेव मामे वचः। Full shloka. पापोत्पात विमोचनाय रुचिरैश्वर्याय मृत्युञ्जय। स्तोत्रध्यान नतिप्रदक्षिण सपर्यालोकनाकर्णने। जिह्वा चित्तशिरोङ्घ्रि हस्तनयन श्रोत्रैरहं प्रार्थितो। माम् आज्ञापय तन्निरूपय मुहुः मामेव मामे वचः। 42nd shloka. गाम्भीर्यं गाम्भीर्यं परिखापदं परिखापदं घनधृतिः घनधृतिः गाम्भीर्यं परिखापदं घनधृतिः कॉमा गाम्भीर्यं परिखापदं घनधृतिः प्राकार प्राकार उद्यद्गुण उद्यद्गुण स्तोमश्चाप्तबलम् स्तोमश्चाप्तबलम्। We will join. उद्यद्गुणस्तोमश्चाप्तबलम्। उद्यद्गुणस्तोमश्चाप्तबलम्। घनेन्द्रियचयो। घनेन्द्रियचयो। We will join. प्राकार उद्यद्गुणस्तोमश्चाप्तबलं घनेन्द्रियचयो। प्राकार उद्यद्गुणस्तोमश्चाप्तबलं घनेन्द्रियचयो। द्वाराणि। द्वाराणि। देहे स्थितः। देहे स्थितः। विद्या। विद्या। वस्तु समृद्धिरित्यखिल। वस्तु समृद्धिरित्यखिल। सामग्री। सामग्री। समेते। समेते। We will join. वस्तु समृद्धिरित्यखिल सामग्री समेते। वस्तु समृद्धिरित्यखिल सामग्री समेते। सदा। सदा। विद्या वस्तु समृद्धिरित्यखिल सामग्री समेते सदा। विद्या वस्तु समृद्धिरित्यखिल सामग्री समेते सदा। दुर्गातिप्रियदेव। दुर्गातिप्रियदेव। मामकमनो दुर्गे। मामकमनोदुर्गे। निवासं। निवासं। कुरु। कुरु। Full line. दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु। दुर्गातिप्रियदेव मामकमनोदुर्गे निवासं कुरु। With tune. गाम्भीर्यं परिखापदं घनधृतिः। गाम्भीर्यं परिखापदं घनधृतिः। प्राकार उद्यद्गुणस्तोमश्चाप्तबलं घनेन्द्रियचयो। प्राकार उद्यद्गुणस्तोमश्चाप्तबलं घनेन्द्रियचयो। द्वाराणि देहे स्थितः। द्वाराणि देहे स्थितः। विद्या वस्तु समृद्धिरित्यखिल सामग्री समेते सदा। विद्या वस्तु समृद्धिरित्यखिल सामग्री समेते सदा। दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु। दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु। Full shloka. गाम्भीर्यं परिखापदं घनधृतिः। प्राकार उद्यद्गुणस्तोमश्चाप्तबलं घनेन्द्रियचयो। द्वाराणि देहे स्थितः। विद्या वस्तु समृद्धिरित्यखिल सामग्री समेते सदा। दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु। 43rd shloka. Words. मा गच्छ। मा गच्छ। त्वमितस्ततो। त्वमितस्ततो। गिरिश भो। गिरिश भो। मय्येव। मय्येव। वासं कुरु। वासं कुरु। Full line. मा गच्छत्वमितस्ततो गिरिश भो कम मय्येव वासं कुरु। मा गच्छत्वमितस्ततो गिरिश भो मय्येव वासं कुरु। स्वामिन्। स्वामिन्। आदिकिरात। आदिकिरात। मामकमनः कान्तार। मामकमनः कान्तार। सीमान्तरे। सीमान्तरे। We will join. मामकमनः कान्तार सीमान्तरे। मामकमनः कान्तार सीमान्तरे। Full line. स्वामिन् आदिकिरात मामकमनः कान्तार सीमान्तरे। स्वामिन् आदिकिरात मामकमनः कान्तार सीमान्तरे। वर्तन्ते। वर्तन्ते। बहुशो मृगा। बहुशो मृगा। मदजुषो। मदजुषो। मात्सर्य। मात्सर्य। मोहादयः। मोहादयः। मात्सर्यमोहादयः। मात्सर्यमोहादयः। Full line. वर्तन्ते बहुशो मृगा मदजुषो कम मात्सर्यमोहादयः। वर्तन्ते बहुशो मृगा मदजुषो मात्सर्यमोहादयः। तान् हत्वा। तान् हत्वा। मृगया। मृगया। विनोद। विनोद। रुचितालाभं। रुचितालाभं। We will join. मृगया विनोद रुचितालाभं। मृगया विनोद रुचितालाभं। च। च। सम्प्राप्स्यसि। सम्प्राप्स्यसि। Full line. तान् हत्वा मृगया विनोद रुचितालाभं च सम्प्राप्स्यसि। तान् हत्वा मृगया विनोद रुचितालाभं च सम्प्राप्स्यसि। With tune. मा गच्छत्वमितस्ततो गिरिशभो। मा गच्छत्वमितस्ततो गिरिशभो। मय्येव वासं कुरु। मय्येव वासं कुरु। स्वामिन् आदिकिरात मामकमनः कान्तारसीमान्तरे। स्वामिन् आदिकिरात मामकमनः कान्तारसीमान्तरे। वर्तन्ते बहुशो मृगा मदजुषो। वर्तन्ते बहुशो मृगा मदजुषो। मात्सर्यमोहादयः। मात्सर्यमोहादयः। तान् हत्वा मृगया विनोदरुचितालाभं च सम्प्राप्स्यसि। तान् हत्वा मृगया विनोदरुचितालाभं च सम्प्राप्स्यसि। Full shloka. मा गच्छत्वमितस्ततो गिरिशभो। मय्येव वासं कुरु। स्वामिन् आदिकिरात मामकमनः कान्तारसीमान्तरे। वर्तन्ते बहुशो मृगा मदजुषो मात्सर्यमोहादयः। तान् हत्वा मृगया विनोदरुचितालाभं च सम्प्राप्स्यसि। 44th shloka. करलग्नमृगः। करलग्नमृगः। करीन्द्रभङ्गो। करीन्द्रभङ्गो। करलग्नमृगः करीन्द्रभङ्गो। करलग्नमृगः करीन्द्रभङ्गो। घनशार्दूल। घनशार्दूल। विखण्डनोस्तजन्तुः। विखण्डनोस्तजन्तुः। Full line. घनशार्दूल विखण्डनोस्तजन्तुः। घनशार्दूल विखण्डनोस्तजन्तुः। गिरिशो। गिरिशो। विशदाकृतिश्च। विशदाकृतिश्च। चेतः कुहरे। चेतः कुहरे। पञ्चमुखोऽस्ति। पञ्चमुखोऽस्ति। मे। मे। कुतो भीः। कुतो भीः। We have to join two lines. गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतो भीः। गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतो भीः। Tune. करलग्नमृगः करीन्द्रभङ्गो। करलग्नमृगः करीन्द्रभङ्गो। घनशार्दूलविखण्डनोस्तजन्तुः। घनशार्दूलविखण्डनोस्तजन्तुः। गिरिशो विशदाकृतिश्च चेतः। कुहरे पञ्चमुखोऽस्ति मे कुतोऽभिः। गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोऽभीः। Full shloka. करलग्नमृगः करीन्द्रभङ्गो घनशार्दूलविखण्डनोऽस्तजन्तुः गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोऽभिः। 45th shloka. Words. छन्दःशाखि। छन्दःशाखि। शिखान्वितैः। शिखान्वितैः। द्विजवरैः। द्विजवरैः। छन्दःशाखिशिखान्वितैर्द्विजवरैः कॉमा। छन्दःशाखिशिखान्वितैर्द्विजवरैः। संसेविते। संसेविते। शाश्वते। शाश्वते। सौख्यापादिनि। सौख्यापादिनि। खेदभेदिनि। खेदभेदिनि। सुधासारैः। सुधासारैः। फलैर्दीपिते। फलैर्दीपिते। Full line. सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते। सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते। चेतः पक्षि। चेतः पक्षि। शिखामणे। शिखामणे। We will join. चेतः पक्षि शिखामणे। चेतः पक्षि शिखामणे। त्यज वृथा। त्यज वृथा। कॉमा सञ्चारम्। सञ्चारम्। अन्यैरलम्। अन्यैरलम्। नित्यं। नित्यं। शङ्करपादपद्म। शङ्करपादपद्म। युगली। युगली। नीडे। नीडे। Will join. शङ्करपादपद्मयुगली नीडे। शङ्करपादपद्मयुगली नीडे। विहारं कुरु। विहारं कुरु। Full line. नित्यं शङ्करपादपद्मयुगली नीडे विहारं कुरु। नित्यं शङ्करपादपद्मयुगली नीडे विहारं कुरु। With tune. छन्दःशाखिशिखान्वितैर्द्विजवरैः। छन्दःशाखिशिखान्वितैर्द्विजवरैः। संसेविते शाश्वते। संसेविते शाश्वते। सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते। सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते। चेतः पक्षिशिखामणे त्यज वृथा। चेतः पक्षिशिखामणे त्यज वृथा। सञ्चारम् अन्यैरलम्। सञ्चारम् अन्यैरलम्। नित्यं शङ्करपादपद्मयुगली नीडे विहारं कुरु। नित्यं शङ्करपादपद्मयुगली नीडे विहारं कुरु। Full shloka. छन्दःशाखिशिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते। चेतः पक्षिशिखामणे त्यज वृथा सञ्चारम् अन्यैरलम्। नित्यं शङ्करपादपद्मयुगली नीडे विहारं कुरु।